शिवशक्त्या युक्तो यदि भवति सक्तः प्रभवितुं न चेदेवं देवो न खल कुशलस्पन्दितुमपि अतस्त्वामाराज्यं हरिहरविरिञ्चादिभिरपि प्रणन्तुं स्तोतुं वा कथमकृतः पुण्यप्रभवति तनीयां सांपांसं तव चरणपङ्केरुहभवं विरिञ्चि सञ्चिन्वन् विरचयति लोकानविकलं वहत्सेनं सौरिः कथमपि सहस्रेण शिरसां हरः संक्षुज्जैनं भजति भसितो दोलनविधिम् अविद्यानामन्तस्तिमिरमिहिरद्वीपनगरे जडानां चैतन्यस्तबकमकरन्दश्रुतिझरी दरिद्राणां चिन्तामणिगुणनिका जन्मजलदौ निमग्नानां दंश मुररिपुवराहस्य भवति त्वदन्यपाणिभ्यमभयवरदो दैवतगणः त्वमैका नैवासि प्रकटितवराभित्यभिनया भयात्रातं दातं फलमिप च वाञ्छा समधिकं शरण्ये लोकानां तव हि चरणावेव निपुणौ हरिस्त्वामाराध्य प्रणतजनसौभाग्यजननी पुरानारी भूत्वा पुररिपुमपेक्षोभमनयत् स्मरोऽपि त्वां नत्वा रतिनैनलेहेन वपुषा मुनीनामप्यन्तः प्रभवितिः मोहाय महतां धनुपौष्पं मौर्वी मधुकरमयी पञ्चविशिखाः वसन्तः सामन्तो मलयमरुदायोधनरदः तदापेकः सर्वं हिमगिरिसुते कामपि कृपाम् अपङ्गते लब्ध्वा जगदिदमनङ्गो विजयते कुनत्काञ्चीदामा करिकलभकुम्भस्तननत परीक्षीणा मध्ये परिणतशरच्चन्द्रवदना धनुर्बाणान् पाशं शृणिमपि दधाना करतलैः पुरस्तादास्तां नः पुरमदितुराहो पुरुषिका सुधा सिन्धोर्मध्ये सुरविटिपिवाटी परिवृते मणिद्वीपे नीपो पवनवति चिन्तामणिगृहे शिवाकारे मञ्चे परमशिवपर्यङ्कनिलयां भजन्ति त्वां धन्याः कतिचिनचिदानन्दलहरीम् महिमूलाधारे कमपि मणिपुरे हुतवहं स्थितं स्वाधिष्ठाने हृदि मरुतमाकाशमुपरि मनोऽपि भ्रूमध्ये सकलमपि भित्त्वा कुलपदं सहस्रारे पद्मे सहरहसि पच्या विहरसे सुधाधारासारे चरणयुगलान्तर्विगलितैः प्रपञ्चं सिञ्चन्ति पुनरपि रसाम्नायमः सः अवाप्या स्वां भूमिं भुजगनिभमज्जुष्टवलयं स्वमात्मानं कृत्वा स्वपिसि कुलकुण्डे कुहरिणी।